देवानादि जनाः तदेवास्मै समां प्रयच्छन्ति तदेनं पुनस्यन्दे राज्याय देवशो राजा भवति। राजाधिराजशिवाय दिव्यमङ्गलकर्पूरज्योतिः। नमः पार्वतीपतये, हर हर महादेव। ॐ विघातपादपोन्मूललीलानुभवलिप्सजा वन्दे मातङ्गभावेन क्रीडन्तं गणनायकं लम्बोदरं श्यामनिभं गणेशं कुठारमक्षस्रजमूर्ध्वकाभ्यां सलड्डुकं दन्तमधःकराभ्यां वामेतराभ्यां ददधानमीडे कुङ्कुमवर्णं चतुर्भुजजुगलं नागमुखं मकुटं सकरण्डम् अङ्कुशलड्डुगदन्तसुपाशं वह्निसदृशं श्रीगणनाथस्वरूपं करस्थकदलीचूत पनसेक्षुकमोदकं बालसूर्यप्रभं वन्दे देवं बालगणाधिपम्। प्राणिनां रक्षणाय अनुदिनमभिकाङ्क्षन् उत्सवारम्भे हिमगिरिवरकन्यां शासनात् ताडयामि। ब्रह्मेन्द्रनारायणरुद्रमूर्तिं स्तुत्वा पुरस्तात् पुरसासनस्य चतुष्पदां चद्विपदां विभूतिं भेरीमहं सम्प्रति ताडयामि। ब्रह्मेन्द्रविष्णुप्रमुखामराणां प्रीति जगद्राजनृणां विभूत्यै यागाधिवासः परमेश्वरस्य यात्रावसिष्ठोत्सवभेरिदाढ्यं तीर्थप्रयोगे मुनिसेवितानाम् अन्यत्र गूढं त्रिगुणं त्रिनेत्रं पैशाचभूतं परमं गणानां मार्गेषु मुख्यं मुरभेरिदाढ्यम् अष्टादशानां गणदेवतानां चराचरैर्भूतहितेन्द्रतृप्तिम् आगच्छ सेव्यं शिवजागतीर्थं ध्वजस्य उत्थापनभेरिताढ्यम्। गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिमीशप्रियम्। गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपालमिदं प्रणमतदेहं प्रकटिततालं षड्गिरि तत्तालमिदं लम्बोदरवरकुञ्जासुरकृतकुङ्कुमवर्णधरम् लम्बोदरवरकुञ्जासुरकृतकुङ्कुमवर्णधरम् श्वेतसुशृङ्गं मोदकहस्तं प्रीतिसपनसफलम्।